ठीक है। हरिओम। ओ ओ ओ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराज्यं ब्रह्मणस्पत आन शृण्वन्नोतिभिः सीदसादनम् ॐ श्री महागणपतये नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ॐ श्री गणपतये नमः। ॐ श्री महासरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ॐ श्री महासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्मा तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहना भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरि ओम श्री गुरुभ्यो नमः। Hari Om. So today on this auspicious day of Ekadashi, today is our Samarpanam. So we request Bhagavan Krishna to accept our small Samarpanam today. Yeah, Reshma, you can start from chapter 2, sloka number 54. ओम श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्नेवात्मना तुष्टः स्थितप्रज्ञस्य दोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यत्सेन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः
बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवर्षे विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवस्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नाम वायुर्नावमिवाम्भसि तस्माद्यस्य वायुर्नाम महा तस्मादस्य महाबाहो महाबाहो निगृहीतानि निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः सर्वेभ्यः तस्य प्रज्ञा तस्य प्रज्ञा प्रतिष्ठिता प्रतिष्ठिता यानि या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूयमानम् अपूयमानमखिलं प्रतिष्ठं समुद्रमापः प्रविशन्ति प्रविशन्ति तद्वत् यद्वत् तद्वत् तद्वत्ता कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् आप भाग पुमान् रहे हो शरति that's why I'm telling हाँ go slow in ओह rhythm अच्छा ऐसा हाँ हाँ विहाय विहाय कामान्यः कामान्यः सर्वान् सर्वान् पुमांश्चरति पुमान् शरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणं दृश्यति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः। कृष्णार्पणमस्तु हाँ अभी तीसरा श्री कृष्णार्पणमस्तु। तीसरा स्टार्ट कीजिए You have to go in rhythm. ओम Don't need to run. Because अभी क्या होता है जब हम by heart करते हैं then what happens? You become familiar with the verses and you tend to go off tune also. So you have to be very careful. Okay? ठीक है? हाँ. Others it was very nice. Yeah. ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः कर्मयोगः। जायसि चेत् कर्मणस्ते अर्जुन मतः। उवाच अर्जुन ध्यायसि उवाच चेत् कर्मणस्ते मता बुद्धिर्जनार्दन जनार्दन तत् किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयात् श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कश्चित् न कर्मणामनारम्भा कर्मणारम्भा नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यस्सनादेव न च सन्न्यस्सनादेव गच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्म कर्मकृत् कृत नहीं आएगा कार्यते जातु तिष्ठ्य जातु तिष्ठत्य कर्म कृत् कार्यते ह्यवशः कर्म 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 प्रकृतिर्जैर्गुणैः ठीक है सो यू हैव टू बी वेरी केयरफुल क्योंकि वहां पे हलंत है तो हलंत में हम लोग वो उच्चारण नहीं करेंगे हलंत को हलंत ही रहने देंगे एंड यू हैव टू वो ट्यून में बैठने के लिए जो उसका प्रीवियस जो अक्षर है उसको इलोंगेट करेंगे ठीक है अच्छा हुआ तो हम कृष्णार्पणमस्तु ओम पूर्णम मद पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते
Om Shanti Shanti Shanti. Hari Om Shri Guru Pyo Namaha. Hari Om Tat Sat.